ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चंद्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामाश्वं पुरुषानहम् अश्वपूर्वां रथामज्जां हस्तिनादप्रबोधिनीं श्रियां देवी मुपाह्वये श्रीमादेवी जाशतां कांसोस्मितां हिरण्यप्राकारमार्धाज्वलन्ती नृपान् तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपाह्वये श्रियम् चंद्रां प्रभासां यशसा ज्वलन्ती श्रियं लोकदेव दुष्टामुदारम् तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतान्यां वृणे आदित्यवर्णो तपसोधिजातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्यालक्ष्मीः उपैत्तु मां देव सकः कीर्तिच्च मणिना सह प्रादुर्भूतोऽस्मिन् राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठ्यामलक्ष्मीर्न्याशयाम्यहम् अभूतिम संवृद्धिं च सर्वं निन्नुदमे गृहात् गन्धद्वारां दुरदर्शां नित्यपुष्टां करीषिणीं ईश्वरीं सर्वभूतानां तामिहोपाह्वये श्रियम् मनसः काममाकूतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य श्रीस्वयुतां यशः कर्धमेन प्रजाभूता मयि सम्भवकर्धमा श्रियं वासय मे कूले मातरं पद्ममालिनीम् आपसृजन्तु स्निग्धानि चिक्लीतवसमे गृहे निज देवी मातरं श्रियं वासय मे कुले आर्द्रा पुष्करिणीं पुष्टिं पिंगलां पद्ममालिनीं चंद्रां हिरण्मयीं लक्ष्मी जातवेदो ममावह आर्द्रां यक्करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मी जातवेदो ममावह मावह जातवेदो लक्ष्मी मनपगामिनीं यस्यां हिरण्यं प्रभूताङ्गो वेदोऽस्यास्वान् विन्देयं पुरुषानहम् यः शुचिः प्रियतो भूत्वा जुहुयादाद्यमन्वहम् श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत् आनन्दकर्धमच्चैव चिक्लीता इसि विश्रुताः ऋषयस्ते त्रयः पुत्रा स्वयं श्रीदेवि देवताः पद्मासने पद्मोरु पद्माक्षी पद्मसंभवे त्वं मां भजस्व पद्माक्षी येन सौख्यं लभाम्यहम् अश्वदायि च गोदायि धनदायि महाधने धनं मे जुषतां देवीं सर्वं कामाञ्च देहि मे पुत्रपौत्रधनं धान्यं हस्त्यस्वादिविगवेरधं प्रजानां भवसि माता आयुष्मन्तं करोतु मां धनमग्निर्धनं वायुर्धनं सूर्यधनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणं धनमश्नुते
चंद्राभां लक्ष्मीशानां सूर्याभां श्रियमीश्वरीं चंद्रसूर्याग्निभां श्रीलक्ष्मीमुपास्महे वैनतेयसोमं पिबसोमं पिबतु वृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनी न क्रोधो न च माच्चर्यं न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सदा वर्षस्तुते विभावरि दिवो अभ्रस्य विद्युतः रोहन्तु सर्वबीजान्यवब्रह्मद्विषो जहि पद्मप्रिये पद्मिनी पद्महस्ते पद्मालये पद्मतलायताक्षी विश्वप्रिये विष्णुमनोनुकूले तत्पादपद्मं मयि सन्निधत्स्व यशा पद्मसनस्ता विपुलकटितटी पद्मपत्रायताक्षी गंभीरावर्तनाभिः तनभरणमिता शुभ्रवस्त्रोत्तरीया लक्ष्मी दिव्यैर्गजेन्द्रैर्मणिगणखचितैः स्नापिता हेमकुम्भैः नित्यं सा पद्महस्ता मम वसतु गृहे सर्वमांगल्ययुक्ता लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरंगधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपांकुरम् श्रीमन्मन्दकटाक्षलब्धविभवः ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां सिद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मी सरस्वती श्रीलक्ष्मीर्वरलक्ष्मीश्च प्रसन्न मम सर्वदा वरांकुशौ पाशमभीति मुद्रां करैर्वहन्तीं कमलसनस्तां बालार्ककोटिप्रतिभां त्रिनेत्रां भजेहं माम्बा माद्यां जगदीश्वरीं तां सर्वमंगलमांगल्ये शिवे सर्वार्धसाधिके शरण्ये त्र्यंबके देवी नारायणि नमोस्तुते नारायणि नमोस्तुते नारायणि नमोस्तुते सरसिजनिलये सरोजहस्ते धवलतरांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवन भूतिकरी प्रसीद मह्यम् ओम विष्णुपत्नीं क्षमां देवीं माधवीं माधवप्रियां विष्णोः प्रियसखीं देवीं नमामच्युतवल्लभां ओम महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् श्रीवच्चस्य मायुष्यमारोग्यमाविधात् पवमानं महीयति धनं धान्यं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः ऋणरोगादिदारिद्र्य पापक्षुद्रापमृत्युवः भयशोकमनस्ताप नश्यन्तु मम सर्वदा श्रिये जातस्त्रिय अनिर्याय श्रियं वयो जरितृभ्यो ददातु श्रियं वसाना अमृतत्वमायान् भजन्ति सज्जः
सविता विदध्यान् श्रियये वैनं त्रच्छिया मदधाति संततं रुचा वशकृत्यं संधत्तं संधीयते प्रजाय पशुभिः य एवं वेदा ॐ महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। ॐ शान्ति शान्ति शान्तिः।